જય શ્રી સ્વામિનારાયણ। આવો સૌ સાથે મળી ઘરે બેઠા લાભાન્વિત થઈએ। આપણ સર્વેને ભગવાન શ્રી હરિમાં પ્રીતિ થાય, તેમના સ્વરૂપની દ્રઢતા થાય, આપણું જીવન ધર્મ જ્ઞાન વૈરાગ્ય ભક્તિથી સભર બને અને ભગવાન શ્રી હરિની પ્રસન્નતાના પાત્ર બનીએ। તેમજ વિશ્વ શાંતિ અને કોરોના મહામારી નિવારણ અર્થે તીર્થધામ સરદારને આંગણે ઉજવાયેલ શ્રી સ્વામિનારાયણ સંપ્રદાયના મહાન ગ્રંથરાજ શ્રીમદ સત્સંગી જીવન હોમાત્મક યજ્ઞ અનુષ્ઠાન પૂજ્ય સદ્ગુરુ સ્વામી શ્રી નિત્ય સ્વરૂપદાસજીના પાવન સાનિધ્યમાં વિદ્વાન સંતો દ્વારા સંસ્કૃત શ્લોક ગાન સાથે શાસ્ત્રોક્ત વેદોક્ત વિધિ સહ યોજાયેલ દ્વિમાસિક પાઠ પારાયણને માણીએ અને આપણે ઘરે બેઠા પુષ્પ અક્ષત વડે આહુતિ આપીએ। હરિ ઓમ સહસ્રશીર્ષા પુરુષઃ સહસ્રાક્ષઃ સહસ્રપાત સભૂમિકો સર્વતઃ પ્રતિષ્ઠદશાંગુલમ પુરુષ એવેતકો સર્વં યદ્ભૂतं જષ્ટ ભાવ્યમ ભૂતામૃતત્વશેષાનો જતન્નેનાતિરોહતિ એતાવાનસ્ય મહિમાતો જાયાશ્ચ પુરુષઃ પાદોસ્ય વિશ્વાભૂતાનિ ત્રિપાદસ્યામૃતં દિવિ ત્રિપાદોર્ધ્વ ઉદેત પુરુષઃ પાદોસ્યેહા ભવત પુનઃ તતો વિખ્વં વ્યક્રામત્સાશનાનશને અભિ તતો વિરાડ જાયત વિરાડ મયા કૃષ્ણેન નિહતાઃ સાર્જુનેન રણેષુ યે પ્રવર્તયિષ્યન્ત્યસુરા સ્થિત્વધર્મં યદાક્ષિતો ધર્મદેવા તદા ભક્તાદ અહં નારાયણો મુનિઃ જનિષ્યે કૌશલે દેશે ભૂમો હિ સામગો દ્વિજઃ મુનિશાપાનૃતાં પ્રાપ્તા નૃષિંસ્તાત તથોદ્ધવમ તતો વીતાસુરેભ્યોऽહં સદ્ધર્માં સ્થાપયન્ન જ સદ્ધર્માં સ્થાપયન્ન જ। બોલો સ્વામિનારાયણ ભગવાનની જય, શ્રી હરિ કૃષ્ણ મહારાજની જય, શ્રી રાધારમણ દેવની જય, શ્રી લક્ષ્મીનારાયણ દેવની જય, શ્રી નરનારાયણ દેવની જય, શ્રી ગોપીનાથજી મહારાજની જય, શ્રી મદન મોહનજી મહારાજની જય, શ્રી કષ્ટભંજન દેવની જય। अथ तृतीय प्रकरणे एकविंशोऽध्यायः। सूरत उवाच स्वामिनारायणाय स्वाहा। ततो भोजयितुं स्वामी क्षत्रियादिन्निजाश्रितान् आज्ञापयन् नृपसोऽपि सत्वरं तानुपाह्यतः। स्वामिनारायणाय स्वाहा। पञ्चार्द्रान् पङ्क्तिर्ह सर्वान् यथार्हं तान् विविशत् परिवेशयितुं तांश्च द्विजानन्यान् स आदिशत्। स्वामिनारायणाय स्वाहा। अन्नं चतुर्विधं सर्वं सत्वरं पर्यवेशयन् द्विजांस्तांस्तेथ मुनिवत् सर्वेषु बुभुजिरे नृप। स्वामिनारायणाय स्वाहा। भुञ्जानान् भगवान् प्रीत्या पुनः पुनरदापयत् पक्वान्नं व्यञ्जनादीनि हसंस्तांश्च सहासयन्। स्वामिनारायणाय स्वाहा। तृप्तानीव समालक्ष्य नृपादिंस्तांस्तवः स्वयं तेषां स्वदः प्रसादोच्छा उदतिष्ठति विप्रभुः। स्वामिनारायणाय स्वाहा। तिष्ठन्नुच्चे स पीठे पृथुलकटितटा बद्धकौशेयवासा
नानापुष्पावतंसः स्थलकमलमिलन् मल्लिकाहारराजिः नानाभक्तेक्षणाब्जै परिरचितमहातोरणश्रीभिरेभिः सग्रासास्य स्फुटोच्चैर्जय जय वचनैर्हासितोऽसौ व्यराजत् स्वामिनारायणाय स्वाहा आहुतेश्च फलमुपागतेन्द्रमुनीन्द्रैः पक्वान्ना भृतपृथुताम्रपात्रहस्ते तस्याग्रे चपलपरागति प्रवीणेस्तद्दोष्णो स्तिमितविलोचनेश्च तस्थे स्वामिनारायणाय स्वाहा दोर्भ्यां तूर्णं गृहीत्वा मुनियुगलधृतात् पात्रतः शष्कुलीनां षट्कं वा सप्तकं वा झटिति पदगतिः प्रत्यमत्रं ददानः पात्रास्थाद्यैरपि स्वैर्विकचसरसिजा भोर्ध्वहस्तद्वयैस्तैः प्रीत्यैवाभ्यर्थ्यमानः स्मितमधुरमुखः पङ्क्तिशः सर्वतो गात् स्वामिनारायणाय स्वाहा एकवारं हरिः कृत्वा सर्वत्र परिवेषणं पर्पिकाखाजकादिश्च समूह पर्यवेशयत् स्वामिनारायणाय स्वाहा परिवेषणचातुर्यान् मुहुः सर्वत्र चेक्षणात् बहुरूप इवादर्शि जनैरचिरकृत् प्रभुः स्वामिनारायणाय स्वाहा गृहाणपिण्डकं सोम गृहाणालर्कशुष्कुलिं मृदलं खाजकमिदं जीववर्मन् गृहाण भो स्वामिनारायणाय स्वाहा गृहाण गोलकं वीररत्नजित्पर्पिकां च भो वदन्नेव हरिः प्रादात् सर्वेभ्योऽपि मुहुर्मुहुः स्वामिनारायणाय स्वाहा हरेः प्रसाद माहात्म्यं विदन्तो भोजकाश्च ते अभुञ्जत् तदा कण्ठं स्वयं चाप्याप्त विस्मयः स्वामिनारायणाय स्वाहा तृप्तत्वाच्च स फूत्कारम् अश्नन् मृदुलशष्कुलिं सुरस्तां ददतं प्राह तुन्दस्फाटो भविष्यति स्वामिनारायणाय स्वाहा इत्युक्तवन्तं तं स्वामी प्राह चिन्तात्र नास्ति वे यतः कृष्णप्रसादान् मश्नतां नोदरं स्वकं स्वामिनारायणाय स्वाहा अनूर्ध्ववदनं नाञ्जं कुर्वन्तं करधूननं दृष्ट्वा करेण तत्पात्रे शष्कुलिं हरिरक्षिपत् स्वामिनारायणाय स्वाहा अब्रुवाणं तथाप्येन दृष्ट्वा दात्स हसन् प्रभुः तिस्रोन्यासः तदचक्रे यूर्ध्वदृक्सिंहगर्जनां स्वामिनारायणाय स्वाहा दूराद्दृष्ट्वा हरिं स्वीयं धूनयन्तं शिरशनैः सोमं दृष्ट्वा तत्समीपं स उपेत्याब्रवीद्वचः स्वामिनारायणाय स्वाहा स्थवीरेण त्वया खाद्यैः न गृहीते मयुत्तमः लज्जिष्यत इति प्रोच्य दद्दौ तस्मै स शाटकान् स्वामिनारायणाय स्वाहा दूरादेव प्रकुर्वन्तम् अलीकं सिंहगर्जनं मान्त्रिकं स प्रभुः प्रापत् तद्विद्विरदनाननं स्वामिनारायणाय स्वाहा पायसेन धृताक्तेन पृथुलं कांस्यभाजनं तदीयं पूरयामास तदोच्चैः सोकरोध्वनिं स्वामिनारायणाय स्वाहा ततोऽन्यत्र हसन् प्रायाद्दोश्चतुर्लड्डुकः प्रभुः रिक्ते हम्मिरजित्पात्रे तान् क्षिप्त्वा जगृहे परान् स्वामिनारायणाय स्वाहा लज्जयेव निषेधन्तं कराभ्यां तमवेत्य च पुनः करस्थास्तान् दत्त्वा सिंहध्वनिमिचीकरत् स्वामिनारायणाय स्वाहा दृष्ट्वा वैरिभयं वृद्धं चर्वन्तं पर्पटं शनैः त्वद्योग्यमेतदित्युक्त्वा प्रादात् तस्मै सपर्पिकां स्वामिनारायणाय स्वाहा एवमानन्दयन् भक्तान् पार्षदान् स्वान् स ईश्वरः सर्वान्नपि मुहुः प्रीत्या यथेष्टं पर्यवेशयत् स्वामिनारायणाय स्वाहा अक्वान्नभृतपात्राणि गृहीत्वा मुनयः प्रभोः समीप एव बहवस्तिष्ठन्ति स्म विचक्षणाः स्वामिनारायणाय स्वाहा समाप्यमान एकस्मिन् पात्रे सद्यो परम्परे न्यधारयन् पूर्णपात्रं नारायण मुनेः पुरः स्वामिनारायणाय स्वाहा हरेः पृष्ठचरो ब्रह्मानन्दो दत्त उवाच तान् एतादृशप्रसादाप्ति राजानो दुर्लभा ननु स्वामिनारायणाय स्वाहा अनित्य एव देहोऽस्ति यूयमित्यपि वेत्थवे अतो वपुर्नादृत्य सम्यग्गश्नीत निर्भयः स्वामिनारायणाय स्वाहा इत्युक्ते तेन जहसोर्भोजकाः
तदाश्च हरिस्वयं सर्वत्र पात्रपूरं हि चकार परिवेषणं स्वामिनारायणाय स्वाहा सहासमित्थं तान् सर्वान् यथेष्टं परिवेश्य च हस्तप्रक्षालनं कृत्वा पीठे तस्थो ततः प्रभुः स्वामिनारायणाय स्वाहा ललाटं शुशुभे तस्य श्रमस्वेदस्य बिन्दुभिः मुक्ताफलानां दामन्या विभूषितमिवार्चकैः स्वामिनारायणाय स्वाहा अतितृप्तांस्तथा चान्तान् स्वस्वावासगमाय सः प्रीत आज्ञापयामास जग्मुस्ते च नराधिप स्वामिनारायणाय स्वाहा गतेषु तेषु भगवान् भोक्तुं तान् परिवेशकान् आज्ञाप्योषितस्ताश्च निजमन्दिरमाययौ स्वामिनारायणाय स्वाहा कृष्णार्थे च स्वयं पाकं शुचिर्भूत्वा विधाय सः तस्मै निवेद्य तच्छेषं बुभुजे धर्मधारकः स्वामिनारायणाय स्वाहा भुक्त्वाथ सम्यक् स्वस्थानं ययुस्ते परिवेशकाः ललिता भोजयामास ततः सर्वाश्च योषितः स्वामिनारायणाय स्वाहा नापितेभ्यः कुलालेभ्यो यन्नार्थिभ्यश्च सर्वशः देशान्तरीयलोकेभ्यः प्रादाच्चान्नं यथोचितं स्वामिनारायणाय स्वाहा दीयतां चेति गृह्यतामिति शब्दो बभूवा वीरतं नृपतेर्मन्दिरे तदा स्वामिनारायणाय स्वाहा जनेभ्यो विभजन्ति तद् अन्नं प्रासादिकं हरेः आसायमपि तस्यान्तं न लेभे ललिता तु सा स्वामिनारायणाय स्वाहा हरेरेव प्रतापं तं जानति साति विस्मया तमेव सर्वभावेन भेजे नित्यमतन्द्रिता स्वामिनारायणाय स्वाहा इत्थं नरेश प्रभुरन्नकूट महोत्सवं सम्यग् सः येनोज्ज्वला कीर्तिरभूज्जगत्यां तस्य क्षितीन्द्रस्य नृपेर्दुरापा स्वामिनारायणाय स्वाहा आसंश्च दीपावलयो निशायां तथा हि पूर्वे हरिमन्दिरादौ सभा महत्या स च तत्र तस्याम् उपाविशत्पीठ उदार ईशः स्वामिनारायणाय स्वाहा इति श्रीमत्सत्सङ्गीजीवने नारायणचरित्रे धर्मशास्त्रे तृतीयप्रकरणे अन्नकूटोत्सवे निजपार्षदोत्तमादिनृपति अथ तृतीयप्रकरणे द्वाविंशोऽध्यायः सुव्रत उवाच स्वामिनारायणाय स्वाहा सदस्थाकीलभक्तोघ वीक्षमाणाननाम्बुजः श्रीनीलकण्ठः प्रोवाच सर्वानथ निजाश्रितान् स्वामिनारायणाय स्वाहा श्रीनारायणमुनिर्वाच स्वामिनारायणाय स्वाहा औद्धवे सम्प्रदायेऽस्मिन् सर्वे सत्सङ्गि संगिताः यूयं भवथ तन्नाम धार्यमन्वर्थकं ततः स्वामिनारायणाय स्वाहा सत्संगेनेव मुक्तिः स्यात् इत्याचार्यमतं हि नः अस्तीति सत्संगपदं निर्वच्मि शृणुताखिलः स्वामिनारायणाय स्वाहा सच्छब्देन परं ब्रह्म साधवश्च तदाश्रिताः प्रोक्तास्तदीयो धर्मश्च शास्त्रं चैतत्रिकाश्रयं स्वामिनारायणाय स्वाहा तत्र विष्णुः परं ब्रह्म योऽसौ कृष्णो नराकृतिः नृत्वेऽपि दिव्यकर्मा च दिव्य एव नृनाट्यधृत् स्वामिनारायणाय स्वाहा तदुक्तधर्मसंस्थाये सद्भक्तास्ते तु साधवः निरूप्यतेऽथ सद्धर्मः साक्षात् भगवतोदितः स्वामिनारायणाय स्वाहा श्रीमद्भागवते प्राह नारदस्तं युधिष्ठिरं राजसूयमखस्यान्ते तमेवाहं ब्रुवे स्फुटं स्वामिनारायणाय स्वाहा श्रीनारद उवाच स्वामिनारायणाय स्वाहा नत्वा भगवते जाय लोकानां धर्महेतवे वक्षे सनातनं धर्मं नारायणमुखाच्छ्रुतं स्वामिनारायणाय स्वाहा योऽवतीर्यात्मनो शयनं दाक्षायण्यां तु धर्मतः लोकानां स्वतयेध्यास्ते तपोबदरिकाश्रमे स्वामिनारायणाय स्वाहा धर्ममूलं हि भगवान् सर्ववेदमयो हरिः स्मृतं च तद्विदां राजन् येन चात्मा प्रसीदति स्वामिनारायणाय स्वाहा सत्यं दया तपः शौचं तितिक्षेक्षा क्षमो दमः अहिंसा ब्रह्मचर्यं च त्यागः स्वाध्याय आर्जवं स्वामिनारायणाय स्वाहा सन्तोषः समदृक्सेवा ग्राम्येहो परमशनैः नृणां विपर्ययेह क्षामौनमात्मविमर्शनं स्वामिनारायणाय स्वाहा अन्नाद्याद्यः संविभागो भूतेभ्यश्च यथार्हता
अर्हतः तेषात्मदेवता बुद्धिः सूतरां नृषु पाण्डव स्वामिनारायणाय स्वाहा श्रवणं कीर्तनं चास्य स्मरणं महताङ्गतेः सेवेज्यावनतिर्दास्यं सख्यमात्मसमर्पणं स्वामिनारायणाय स्वाहा नृणामयं परो धर्मं सर्वेषां समुदाह्यतः त्रिशल्लक्षणवान् राजन् सर्वान्नात्मा येन तुष्यति स्वामिनारायणाय स्वाहा इत्थं श्रीनारदः प्राह सतो धर्मान् युधिष्ठिरं तेषामर्थं तत्त्वतोऽहं कथयामि समासतः स्वामिनारायणाय स्वाहा तत्र सत्यं तु जीवानां हितकृद्वचनं मतं परदुःखासहिष्णुत्वं दयानत्वात्मबन्धकृत् स्वामिनारायणाय स्वाहा यया भवेदपयशः स्वस्य वा स्वानुयायिनां साप्यस्माकं मते नूनं दया नैवास्ति सम्मता स्वामिनारायणाय स्वाहा व्रतोपवासकृच्छ्राणि स्वधर्मश्च तपोमतं शौचं तु द्विविधं प्रोक्तं बाह्यं चाभ्यन्तरं तथा स्वामिनारायणाय स्वाहा तत्र बाह्यं मृदं भुभ्याम् अस्पर्शात् पापकर्मणां त्यागाच्च मद्यमांसादिस्तथा साङ्कर्यकर्मणः स्वामिनारायणाय स्वाहा आभ्यन्तरं तु सर्वेषाम् आत्मवच्छुभचिन्तनं मानसानां मलानां च सद्विचारेण शोधनं स्वामिनारायणाय स्वाहा यत्प्राप्तं देशकालाभ्यां दुःखं प्रारब्धकर्मणा तत्सम्मर्षस्थितिक्षेक्षा युक्तायुक्तविवेचनं स्वामिनारायणाय स्वाहा शमस्तु मनसोक्षोमः पञ्चर्भिर्विषयैरपि प्रोक्तो बाह्येन्द्रियाणां च निग्रहो कार्यतोद्यमः स्वामिनारायणाय स्वाहा आलिक्षाय आमनुष्यात् प्राणिमात्रस्य सर्वथा अद्रोहो बुद्धिपूर्वं यः सात्वहिंसेति कथ्यते स्वामिनारायणाय स्वाहा आत्मघातानाचरणं स्वर्गार्थमपि शोच्यते ब्रह्मचर्यं चागृहीणाम् अष्टदास्त्रिविवर्जनं स्वामिनारायणाय स्वाहा गृहस्थानां तु तत्प्रोक्तं परस्त्रीसङ्गवर्जनं त्यागस्तत्स्वस्त्रियाश्चोक्तं व्रतश्राद्धाः पर्वसु स्वामिनारायणाय स्वाहा अष्टधा पुरुष त्यागो विधवानां तदुच्यते स्त्रीणां च सधवानां तत्परपुंसगवर्जनं स्वामिनारायणाय स्वाहा त्यागस्वशक्तितो दानं पदार्थानां स्त्रियं विना स्वाध्यायस्वोचितस्तोत्र मन्त्रादेशक्तितो जपः स्वामिनारायणाय स्वाहा आर्जवं वक्रता त्यागः सन्तोषोऽन्याशुकादिषु देवलब्ध्वेष्वलम्बुस्धिस्तथास्ते यस्य वर्जनं स्वामिनारायणाय स्वाहा ब्रह्मचर्यादिनियमैर्युक्तानां कृष्णसेविनां सेवोक्ता समदृक्सेवा विनयेनानुवर्तनं स्वामिनारायणाय स्वाहा शनिः शनिर्ग्राम्यसौख्याद्विरामः संसृतिप्रदात् अनुद्योगस्तदर्थं च ग्राम्ये परमो मतः स्वामिनारायणाय स्वाहा प्रोक्ता विपर्ययेहेक्षा ग्राम्यसौख्याप्तये नृणां बहुधा यतमानानां दुःखबाहुल्यदर्शनं स्वामिनारायणाय स्वाहा वृथा प्रलापतो बुद्ध्या निवृत्तिर्मौनमुच्यते देहात्मपृथक्तया ज्ञानं जीवास्यात्मविमर्शनं स्वामिनारायणाय स्वाहा यथोचितं तु जीवेभ्यो दत्वैवान्नोदकादि च तस्योपभोगाचरणं संविभाग इतीर्यते स्वामिनारायणाय स्वाहा ज्ञात्वैव व्यापकं विष्णुं सर्वभूतेषु सन्नतिः ज्ञेयात्मदेवतार्बुद्धिर्मानमत्सरवर्जनं स्वामिनारायणाय स्वाहा कथामृतस्य श्रीविष्णोः पानं श्रवणमुच्यते गुणानां गायनं तस्य प्रेम्णा कीर्तनमुच्यते स्वामिनारायणाय स्वाहा तस्य मूर्तिर्यदे ध्यानं नित्यदा स्मरणं मतं तस्य निश्चिद्मभावेन सदा सेवानुवर्तनं स्वामिनारायणाय स्वाहा विधिना पूजनं चेज्या तस्य शक्त्यनुसारतः नमस्कारश्च साष्टाङ्गं तस्मा अवनतिर्मता स्वामिनारायणाय स्वाहा परिचर्या तस्य दास्यं सख्यं स्नेहातिशायिता सर्वथा तदधीनत्वं प्रोक्तामात्मसमर्पणं स्वामिनारायणाय स्वाहा सद्धर्म एष कथितस्त्रिंशल्लक्षणवान् परः सच्छब्दार्थ इति त्रेधा तत्त्वतोऽत्र निरूपितः स्वामिनारायणाय स्वाहा सच्छब्दवाच्यमेतव च
स्त्रीतयं वत्यत्र वर्णितं स्यात् तत्शास्त्रमुदीतं संक्षिप्तं वापि विस्तृतं स्वामिनारायणाय स्वाहा। वेदा श्रीमद्भागवतं नीतिश्च विदुरोदिता विष्णोर्नाम सहस्रं च गीता भागवती तथा स्वामिनारायणाय स्वाहा। शारीरकाख्यसूत्राणि याज्ञवल्क्यस्मृतिस्तथा श्रीवासुदेव माहात्म्यम् इति तज्ज्ञेयमष्टकं स्वामिनारायणाय स्वाहा। येन श्रुता भवेयुश्च सद्ग्रन्था एतदष्टकं तेऽपि सच्छास्त्रमित्युक्ता मुमुक्षूणां हितावहः स्वामिनारायणाय स्वाहा। सत्शब्दार्थ इति प्रोक्तः संगशब्दार्थ उच्यते। सतः कृष्णस्य संगस्तु साक्षात् भक्तिर्दृढं स्थिरा स्वामिनारायणाय स्वाहा। साधूनां च सतां संगः सेवार्चा तद्वच स्थितिः धर्माणां तु सतां संगस्तदत्यागविपद्यपि स्वामिनारायणाय स्वाहा। सतः शास्त्रस्य संगस्तु कृष्ण भक्त्यादिपुष्टये श्रवणं कीर्तनं प्रीत्या पाठनं श्रवणं तथा स्वामिनारायणाय स्वाहा। एतेषां हि सतां संगो येषां मिदृग्भवेद् भुवि सत्संगिनस्ते कथिताः संप्रदाय इहोद्धवे स्वामिनारायणाय स्वाहा। एत एकान्तिका भक्तः कथ्यन्ते शास्त्रदर्शिभिः सन्तो भागवताश्चैव सात्वतः साधवस्तथा स्वामिनारायणाय स्वाहा। भक्ता एते तु देहान्ते धाम गोलोकमुत्तमं लभन्ते राजते यत्र श्रीराधाकृष्ण ईश्वरः स्वामिनारायणाय स्वाहा। एतं विहाय सत्संगं सज्जन्तेऽन्यत्र ये सति कुसंगिनस्ते विज्ञेया असदिशादिसंगिनः स्वामिनारायणाय स्वाहा। कालो माया स्वभावश्च कर्म तामस देवताः अस्वातन्त्र्यादिमे प्रोक्ता असदीश्वर संज्ञकाः स्वामिनारायणाय स्वाहा। कालाद्युपासका विष्णुं विहाय परमेश्वरं श्रुति स्मृति विरुद्धेः असन्तः साधु संज्ञकाः स्वामिनारायणाय स्वाहा। दम्भमान कलिक्रोध हिंसा लोभस्मरादयः अधर्म सर्गजाः पाप असन्तो धर्म विभ्रमाः स्वामिनारायणाय स्वाहा। असद्येतत्त्रयं यत्र वर्णितं स्यान्निजेच्छया असच्छास्त्रं तु तत्प्रोक्तम् अल्पं वा महदस्तु तत् स्वामिनारायणाय स्वाहा। एतच्चतुष्टये सक्ता ये नरा असति ध्रुवं कुसंगिनस्त एवोक्ता दम्भभक्तादिनामकाः स्वामिनारायणाय स्वाहा। जना असिद्धियस्त्वेते पाषण्डी गुरुभिर्मुहुः वंशिता वित्तयोषादिर्ग्रहणे त्यजन्ति स्वामिनारायणाय स्वाहा। सतर्षयन्ते ते थैषां दृष्ट्वा शीलं तु दुष्करं हित्वा तानथ कुण्डादीन् श्रित्वा क्रीडन्ति कीशवत् स्वामिनारायणाय स्वाहा। ततस्ते गुरुभिः साकं शिष्यसंज्ञः कुसंगिनः प्रयान्ति नराकान् घोरान् देहान्ते नात्र संशयः स्वामिनारायणाय स्वाहा। इति सत्संगशब्दार्थ दीप उद्दीपितो मया ज्ञात्वा तेनान्वहं सन्तः संगम्य ईश्वरादयः स्वामिनारायणाय स्वाहा। सत्संगदीपकमिमं कुमताद्धकारान् नाशं समाश्रयन्ति सह श्रुतिकीर्तनाभ्यां सोज्ञानसन्तमसतो भवबन्धहेतोर्मुक्तो भवत्यभिमतं लभते च सौख्यं स्वामिनारायणाय स्वाहा। सुव्रत उवाच स्वामिनारायणाय स्वाहा। श्रुत्वा गुरोर्वचनमेतदसंशयं ते भक्तास्तदेकशरणा जगृहुः शिरोभिः आज्ञापिता निज निजां वसतिं ययुस्ते तेनाथ सोऽप्युटजमात्मन आजगम स्वामिनारायणाय स्वाहा। इति श्रीमत्सत्सङ्गीजीवने नारायणचरित्रे धर्मशास्त्रे तृतीयप्रकरणे अन्नकूटोत्सवे सत्संगदीपप्रकाशन नाम 22 स्वामिनारायणाय स्वाहा। स्वामिनारायण भगवाननी जय। जय सद्गुरु स्वामी प्रभु जय सद्गुरु स्वामी सहजानंद दयालु सहजानंद दयालु बलवंत बहुनामी प्रभु जय सद्गुरु स्वामी। चरण सरोज तमारा बंधु कर जोड़ी प्रभु बंधु कर जोड़ी चरणे शीश धराती
ચરણે શીશ ધરાથી દુઃખ નાખ્યા તોડી પ્રભુ જય સદગુરુ સ્વામી નારાયણ નરવ્રાતા દ્વિજ કુળ તનુ ધારી પ્રભુ દ્વિજ કુળ તનુ ધારી પામર પતિત ઉધાર્યા પામર પતિત ઉધાર્યા અગણિત નર નારી પ્રભુ જય સદગુરુ સ્વામી નિત્ય નિત્ય નૌતમ લીલા કરતાય અવિનાશી પ્રભુ કરતાય અવિનાશી 68 તીરથ ચરણે 68 તીરથ ચરણે કોટી ગયા કાશી પ્રભુ જય સદગુરુ સ્વામી પુરુષોત્તમ પ્રગટનું જે દર્શન કરશે પ્રભુ જે દર્શન કરશે કાળ કર્મથી છૂટી કાળ કર્મથી છૂટી કુટુંબ સહિત તરશે પ્રભુ જય સદગુરુ સ્વામી આયવસર કરુણાનિધિ કરુણા બહુ કીધી વાલે કરુણા બહુ કીધી મુક્તાનંદ કહે મુક્તિ મુક્તાનંદ કહે મુક્તિ સુગમ કરી સીધી પ્રભુ જય સદગુરુ સ્વામી જય સદગુરુ સ્વામી પ્રભુ જય સદગુરુ સ્વામી સહજાનંદ દયાળુ સહજાનંદ દયાળુ બળવંત બહુનામી પ્રભુ જય સદગુરુ સ્વામી બોલો સ્વામિનારાયણ ભગવાનની જય। अगर ये वीडियो आपको पसंद आया हो तो लाइक करें और शेयर करना मत भूलिए। सब्सक्राइब करें सरदार कथा चैनल को और बेल आइकॉन पर क्लिक करना मत भूलिए लेटेस्ट वीडियो सबसे पहले पाने के लिए।